सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। नोबेल् पुरस्कारविजेता भारतरत्नं चन्द्रशेखरवेङ्कटरामः प्रसिद्धः वैज्ञानिकः। सः प्रतिदिनं देवपूजानिमित्तम् उपनिषदादिग्रन्थपारायणाय च कञ्चित् समयं नियततया व्ययीकरोति स्म। तस्य एतत् आचरणं जानन् कश्चन वैज्ञानिकः तम् अवदत्, भवान् तु प्रसिद्धः विज्ञानी, यानि विज्ञानसिद्धानि न, तादृशेषु अंशेषु भवतः प्रवृत्तिः न उचिता। धार्मिककार्येषु विश्वासः सर्वथा अनुचितः। एतत् सर्वं किमर्थं करोति भवान् इति। परलोकहिताय सद्गतिप्राप्तये च इति अवदत् वेङ्कटरामवर्यः। परलोकः? सः किं विज्ञानसिद्धः? परलोकः अस्ति इत्यत्र किं प्रमाणम्? यस्य पूजा क्रियते सः भगवान् कुत्र अस्ति? सः किं भवता दृष्टः? सः विज्ञानी अपृच्छत्। तदा वेङ्कटरामवर्यः अवदत्, विज्ञानिना मया विज्ञानसिद्धेषु एव अंशेषु प्रवृत्तिः दर्शनीया इति तु सत्यं, किन्तु भगवान् नास्ति, परलोकः अपि नास्ति इत्यत्र विज्ञानेन किमपि प्रमाणं न दर्श्यते खलु? प्रमाणरहितानि तत्त्वानि तानि, तादृशेषु विज्ञानिना न प्रवर्तनीयं सर्वथा। भगवतः अस्तित्वं, परलोकः, पुनर्जन्म, सद्गतिः इत्यादीनि तत्त्वानि इदानीं तु विज्ञानप्रमाणसिद्धानि न। भाविनिकाले तानि प्रमाणसिद्धानि यदि भवेयुः तर्हि न किमपि आश्चर्यम्। प्रमाणरहितानां निमित्तं मया प्रतिदिनं यः समयः दीयते सः व्यर्थः भवेत् कदाचित्। तद्विषये अधिकचिन्ता नास्ति मम। समयः यदि न दीयेत तर्हि भाविनिकाले तेषां विषये यदि प्रमाणं लभ्येत तर्हि मया पश्चात्तापः अनुभोक्तव्यः स्यात्। जीवने मया एतेषां निमित्तं समयः न दत्तः इति। तादृशेन पश्चात्तापेन किम्? दैनिकनियमैः यदि वयम् आत्मानं बध्नीयाम तर्हि फलं न प्राप्येत चेदपि नियमपालनप्रवृत्तिः तु अस्मान् उपकुर्यात् एव। अतः एव अहं स्वजीवने कांश्चन दैनिकनियमान् पालयामि इति अवदत् वेङ्कटरामवर्यः। एतस्य श्रवणात् सः वैज्ञानिकः निरुत्तरः जातः।